அனைவருக்கும் என்னுடைய நமஸ்காரங்கள். போன ஆடியோவில் 10வது ஸ்கந்தத்துல 21வது அத்தியாயத்தை பார்த்தோம். இந்த ஆடியோவில் 22வது அத்தியாயத்தை பார்க்கலாம். ஓம் நமோ பகவதே வாசுதேவாய. அத द्वाविंशोऽध्यायः. श्रीशुक उवाच हेमन्ते प्रथमे मासि नन्दौ व्रजकुमारिकाः चेरुर्हविष्यं भुञ्जानाः कात्यायनि अर्चनव्रतम् आप्लुत्याम्बसि कालिन्द्या जलान्ते चोदितेरुणे कृत्वा प्रतिकृतिं देवी आनर्चुर्नृपसैकतीं गन्धैर्माल्यैः सुरभिभिः बलिभिर्धूपदीपकैः उच्चावचैश्चोपहारैः प्रवालफलदण्डुलैः कात्यायनि महामाये महायोगिन्यदीश्वरी नन्दगोपसुतं देवी पतिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजां चक्रुः कुमारिकाः। एवं मासं व्रतं चेरुः कुमार्यः कृष्णचेतसः भद्रकालीं समानर्चुः भूयान्नन्दसुतपतिः उषस्युत्थाय गोत्रैवैः अन्योन्या बद्धबाहवः कृष्णम् उच्चैर्जगुर्यान्त्यः कालिन्द्यां स्नातुमन्वहम् नद्यां कदाचित् आगत्य तीरे निक्षिप्य पूर्ववत् वासांसि कृष्णं गायन्त्यः विजह्रुः सलिले मुदा भगवान् तत् अभिप्रेत्य कृष्णो योगेश्वरेश्वरः वयस्यैरावृतस्तत्र गतस्तत्कर्म सिद्धये तासां वासांस्युपादाय नीपमारुह्य सत्वरः हसद्भिप्रहसन् बालैः परिहासम् उवाचः अत्रागत्या बलात्कामं स्वं स्वं वास प्रगृह्यताम् सत्यं ब्रुवाणि नो नर्म यद्यूयं व्रतकर्षिताः न मयोदितपूर्वं वा अनृतं तदिमे विदुः एकैकसप्रतिच्छद्वं सहैवोत सुमध्यमाः तस्य तत्क्षेलितं दृष्ट्वा गोप्य प्रेम परिप्लुताः व्रीडिता प्रेक्ष्य चान्योद्यं जातः सा न निर्ययुः एवं ब्रुवति गोविन्दे नर्मणा क्षिप्तचेतसः आकण्ठमग्नासीतोदे वेपमानास्तमब्रुवन् मानयं भो कृतास्त्वां तु नन्दगोपसुतं प्रियं जानीमोऽङ्गव्रजश्लाघ्यं देहि वासांसि वेपिताः श्यामसुन्दरते दास्यः करवामतवोदितं देहि वासांसि धर्मज्ञ नो चेत्राज्ञो ब्रुवामहे। श्रीभगवानुवाच भवत्यो यदि मे दास्यो मयोक्तं वा करिष्यत अत्रागत्य स्ववासांसि प्रतिच्छन्तु शुचिस्मिताः ततो जलाशयात् सर्वाः धारिकाः शीतवेपिताः पाणिभ्यां योनिमाश्चाद्य प्रोक्तेरुत्शीतकर्षिताः भगवान् आहता वीक्ष्य शुद्धभावप्रसादितः स्कन्दे निधाय वासांसि प्रीतः प्रोवाच सस्मितम् यूयं विवस्त्राय दपो धृतौ व्रता व्यगाहतैतत्तदुदेव हेलनम् बद्ध्वाञ्जलिं मूर्ध्नि अपनुत्तयों हसः कृत्वा नमोदो वसनं प्रगृह्यताम् इत्यच्युतेनाभिहिता व्रजाभला मत्वा विवस्त्रा प्लवनं व्रतच्युतिम् तत्पूर्तिकामास्तदशेषकर्मणाम्
साक्षात्कृतं नेमुरवद्यमृग्यतः तास्तथा वनथा दृष्ट्वा भगवान् देवकीसुतः वासांसि ताभ्यप्रायच्छत् करुणस्तेन तोषितः दृढं प्रलब्धास्त्रपया च हापिताः प्रस्तोभिता क्रीडनवच्चकारिताः वस्त्राणि चैवापहृतानि अताप्यमुं तानाभ्यसूयन् प्रियसङ्गनिर्वृताः परिदाय स्ववासांसि प्रेष्ठसङ्गम् असञ्चिताः गृहीतचित्तानो चेलुः तस्मिन् लज्जायिते क्षणाः तासां विज्ञाय भगवान् स्वपादस्पर्शकाम्यया धृतव्रतानां सङ्कल्पम् आह दामोदरो बलाः सङ्कल्पो विदितः साध्यो भवतीनां मदर्चनम् मयानुमोदितः सोऽसौ सत्यो भवितुम् अर्हति न मय्यावेशितधियाम् कामः कामाय कल्पते वर्जिता क्वथिता दानाः प्रायो बीजाय नेष्यते याता बलाव्रजं सिद्धा मयेमारंस्यताक्षपाः यदुद्दिश्य व्रतमिदं चेरुर्आर्यार्चनं सतीः श्रीशुक उवाच इत्यादिष्टा भगवता लब्धकामः कुमारिकाः ध्यायन्त्यस्तत्पदाम्बोजम् कृच्छ्रान्निर्विवसुर्व्रजम् अथ गोपैः परिवृतो भगवान् देवकीसुतः वृन्दावनात् गतो दूरम् चारयन् गात्सहाग्रजः निदागार्कातपेतिग्मे छायाभिस्वाभिरात्मनः आतपत्रायितान् वीक्ष्य द्रुमानाः व्रजौकसः हे स्तोक कृष्ण हे अंशो श्रीरामन् सुबलार्जुन विशाल वृषभ तेजस्विन् देव प्रस्तवरूतप पश्यतैतान् महाभागान् परार्तैकान्त जीवितान् वातवर्षातपहिमान् सहन्तो वारयन्ति नः अहो येषां वरं जन्म सर्वप्राणि उपजीवनम् सुजनस्येव येषां वै विमुखा यान्ति नार्तिनः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्ति तोक्मै कामान्वितन्वते एतावज्जन्म साफल्यम् देहिनामिह देहिषु प्राणैरर्थैर्दिया वाचा श्रेययेवाचरेत् सदा इति प्रवालस्तबक फलपुष्पदलोत्करैः तरूणां नम्रशाकानां मध्येन यमुनां गतः तत्र गह्वाययित्वापः सुमृष्टाः शीतलाः शिवाः ततो नृपः स्वयं गोपाः कामं स्वादुपपुर्जलम् तस्या उपवने कामं चारयन्तः पशून् नृप कृष्णरामौ उपागम्य क्षुधार्ता इदमब्रुवन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीवस्त्रापहरणं नाम द्वाविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।